प्रियमे तस्य श्रद्धैव शिरः ऋतं दक्षिणपक्षः सत्यमुत्तरपक्षः योग आत्मा महत्पुच्छं प्रतिष्ठा तदप्येद श्लोको भवति विज्ञानं यज्ञं तनुते कर्माणि तनुतेऽपि च विज्ञानं देवाः सर्वे ब्रह्मज्येष्ठमुपासते विज्ञानं ब्रह्म चेद्वेद तस्माच्चेन्न प्रमाद्यति शरीरे पाप्मनो हित्वा सर्वान् कामान् समश्नुत इति तस्यैष एव शारीर आत्मा यः पूर्वस्य तस्मात् बाह्ये तस्मात् विज्ञानमयात् अन्योऽन्तර आत्मानन्दमयः तेनैष पूर्णः समायेष पुरुषमिथ एव तस्य पुरुषमिथता अन्वयं पुरुषविधः तस्य प्रियमेव शिरः मोदो दक्षिणपक्षः प्रमोद उत्तरपक्षः आनन्द आत्मा ब्रह्मपुच्छं प्रतिष्ठा तदप्येष श्लोको भवति असन्नेव स भवति असद्ब्रह्मेति वेद चेत् अस्ति ब्रह्मेति चेद्वेद सन्तमेनन्तदो विदुरिति तस्यैष एव शारीर आत्मा यः पूर्वस्य अथातो न प्रश्नाः उता विद्वानमुल्लोकं प्रेत्य कश्चन गच्छति।